दर्शनम्। ॐ चित्रं देवानामुदगादनेकञ्चक्षुरमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुषश्च नवो नवो भवति जायमानः अह्नाङ्केतुरुषसामेत्यग्रं भागं देवेभ्यो विदधात्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः। सभायै नमः। श्री स्वामीचरणेभ्यो नमो नमः। अप्रत्यक्षानि शास्त्राणि विवादास्तेषु केवलं प्रत्यक्षं ज्योतिषं शास्त्रं चंद्रसूर्यौ च साक्षिणौ इति प्रसिद्धम्। अन्यशास्त्राणाम् अपेक्षया ज्योतिषशास्त्रं प्रधानं, यतो हि अत्र वादार्थम् अवकाशः न भवति। यतो हि साक्षिणौ सूर्याचन्द्रमसौ। सर्वं विश्वं सूर्याधारितं। तदेव अस्मिन् मन्त्रे चित्रं देवानां चित्रम् अनेकम् उदगात्। देवानां चक्षुः अनेकम् उदगात्। केषां देवानां? तर्हि मित्रस्य वरुणस्य अग्नेः। अग्निशोमात्मकं सर्वं जगत्स्थावरजङ्गमम् इति प्रसिद्धमेव। वरुणस्यैव एकं रूपं मित्रम् इति कृत्वा सर्वेषां चक्षुः दर्शकं दर्शनयोग्यं तादृशं सूर्यमण्डलम् आप्राह आसमन्तात् प्रकाशयति, सर्वं ब्रह्माण्डं प्रकाशयति। द्यावा पृथिवी अंतरिक्षम आप्राह। द्युलोकः, द्युलोकेन स्वहः महः जनः तपः सत्यम् एतेषां सर्वेषाम् उपरि लोकानां प्रकाशकं सूर्यमण्डलं। तथैव पृथिवी इति पदेन पृथिव्याः अधोभागे वर्तमानानि पातालादीनि लोकानि, पातालादिलोकाः, तेषाम् अपि प्रकाशकं तादृशं सूर्यमण्डलम् आप्राह। मध्ये वर्तमानम् अंतरिक्षम् अपि। कः एषः? तर्हि सूर्यः सर्वस्य जगतः प्रेरकः, सर्वस्य जगतः आधारः। तादृशः सूर्यः तस्थुषः जगतः च आत्मा। अनेन अत्र या विद्वत् परिषत् वेद धर्म आगम सिद्धांत ज्योतिष शास्त्र इमानि पदानि अत्र लिखितानि सन्ति। एतेषाम् अनुयायिनः अनुष्ठातारः विद्वांसः सामान्याः सर्वेषामपि आत्मत्वेन विद्यमानः सूर्यः
तं वयम् आदौ स्मरामः। सः अस्माकं सर्वेषाम् आश्रयणीयः उपासनीयः। तस्यैव अनुग्रहेण वयम् आयुः आरोग्यम् ऐश्वर्यं सर्वं प्राप्स्यामः। यथा सूर्यः तथैव द्वितीयं नेत्रं भगवतः चन्द्रः। तस्य विषये एवं नवो नवो भवति, जायमानः सन् नवो नवो भवति। यदा यदा उत्पद्यते तदा तदा प्रतिनित्यं नूतनः एव भवति। प्रतिपच्चन्द्रमा इव द्वितीया चन्द्रमः नास्ति, द्वितीया चन्द्रमः इव तृतीया चन्द्रमः नास्ति। अतः जायमानः सन् नवो नवो भवति। पुनः कथं जायते, कथम् उत्पद्यते? तर्हि अह्नां केतुः प्रतिपत् प्रभृति पूर्णिमापर्यन्तं शुक्लपक्षे, प्रतिपत् प्रभृति अमापर्यन्तं कृष्णपक्षे सर्वदिनानां केतुः प्रकाशकः, केतुः इत्यस्य सूचकः, दर्शकः इति भवति। उषसाम् अग्रमेति इति पदेन सूर्यस्य वा इदं पदम् अथवा कृष्णपक्षे चन्द्रमसः कृते इदं पदं वा इति द्विविधमपि वक्तुं शक्यते। सः चन्द्रमाः भागन्देवेभ्यः विदधाति। अद्य गौरीपूजनं कर्तव्यम्, अद्य गणेशपूजनम्, अद्य नागपूजनम्, अद्य स्कन्दपूजनम्, एवं कः निर्णयं करोति? चन्द्रः निर्णयं करोति। चन्द्रकारणेन अद्य तृतीयातिथिः इति अवगम्यते। अतः सः सर्वेषां भागं कुर्वन् अस्माकं सर्वेभ्यः दीर्घमायुः प्रतिरति, विस्तारयति। तादृशौ चन्द्रसूर्यौ प्रणम्य सर्वेभ्यः धन्यवादान् प्रणामान्। जयतु भारतं, जयतु संस्कृतम्। दर्शनम्